श्रीकृष्णाष्टकम्। श्रियाश्लिष्टो विष्णुः स्थिरचरवपुर्वेदविषयो धियां साक्षी शुद्धो हरिरसुरहन्ताब्जनयनः गदीशङ्खी चक्री विमलवनमाली स्थिररुचिः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः यतः सर्वं जातं वियदनिलमुख्यं जगदिदं स्थितौ निःशेषं यो वति निजसुखांशेन मधुहा लये सर्वं स्वस्मिन् हरति कलया यस्तु स विभुः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः असूनायं म्यादौ यमनियममुख्यैः सुकरणैः निरुध्येदं चित्तं हृदि विलयमानीय सकलम् यमीड्यं पश्यन्ति प्रवरमतयो मायिनमसौ शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः पृथिव्यां तिष्ठन् यो यमयति महीं वेदनधरा यमीत्यादौ वेदो वदति जगतामीशममलं नियन्तारं ध्येयं मुनिसुरनृणां मोक्षदमसौ शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः महेन्द्रादिर्देवो जयति दितिजानयस्य बलतो न कस्य स्वातन्त्र्यं क्वचिदपि कृतौ यत्कृतिमृते कवित्वादेर्गर्वं परिहरति योऽसौ विजयिनः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः नरातङ्कोत्तङ्कः शरणो भ्रान्तिहरणो घनश्यामः वामो व्रजशिशु वयस्योऽर्जुनसखः स्वयं भूर्भूतानां जनक उचिताचारसुखदः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः यदा धर्मग्लानिर्भवति जगतां क्षोभकरणी तदा लोकस्वामी प्रकटितवपुः सेतुधृगजः सतां धाता स्वच्छो निगमगणगीतो व्रजपतिः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः इति हरि
रखिलात्माराधितः शङ्करेण श्रुतिविशदगुणोऽसौ मातृमोक्षार्थमाद्यः यतिवरनिकटे श्रीयुक्त आविर्बभूव स्वगुणव्रत उदारः शङ्खचक्राब्जहस्तः श्रियाश्लिष्टो विष्णुः स्थिरचरवपुर्वेदविषयो धियां साक्षी शुद्धो हरिरसुरहन्ताब्ज नयनः गदीशङ्खी चक्री विमलवनमाली स्थिररुचिः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः यतः सर्वं जातं वियदनिलमुख्यं जगदिदं स्थितौ निःशेषं यो वति निजसुखांशेन मधुहा लये सर्वं स्वस्मिन् हरति कलया यस्तु स विभुः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः असूनायं म्यादौ यमनियममुख्यैः सुकरणैः निरुध्येदं चित्तं हृदि विलयमानीय सकलम् यमीड्यं पश्यन्ति प्रवरमतयो मायिनमसौ शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः पृथिव्यां तिष्ठन् यो यमयति महीं वेदनधरा यमीत्यादौ वेदो वदति जगतामीशममलम् नियन्तारं ध्येयं मुनिसुरनृणां मोक्षदमसौ शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः महेन्द्रादिर्देवो जयति दितिजानयस्य बलतो न कस्य स्वातन्त्र्यं क्वचिदपि कृतौ यत्कृतिमृते कवित्वादेर्गर्वं परिहरति योऽसौ विजयिनः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः नरातङ्कोत्तङ्कः शरणो भ्रान्तिहरणो घनश्यामः वामो व्रजशिशु वयस्योऽर्जुनसखः स्वयं भूर्भूतानां जनक उचिताचारसुखदः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः यदा धर्मग्लानिर्भवति जगतां क्षोभकरणी तदा लोकस्वामी प्रकटितवपुः सेतुधृगजः सतां धाता स्वच्छो
निगमगणगीतो व्रजपतिः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः इति हरिरखिलात्माराधितः शङ्करेण श्रुतिविशदगुणोऽसौ मातृमोक्षार्थमाद्यः यतिवरनिकटे श्रीयुक्त आविर्बभूव स्वगुणवृत उदारः शङ्खचक्राब्जहस्तः श्रियाश्लिष्टो विष्णुः स्थिरचरवपुर्वेदविषयो धियां साक्षी शुद्धो हरिरसुरहन्ताब्ज नयनः गदीशङ्खी चक्री विमलवनमाली स्थिररुचिः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः यतः सर्वं जातं वियदनिलमुख्यं जगदिदं स्थितौ निःशेषं यो वति निजसुखांशेन मधुहा लये सर्वं स्वस्मिन् हरति कलया यस्तु स विभुः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः असूनायं म्यादौ यमनियममुख्यैः सुकरणैः निरुध्येदं चित्तं हृदि विलयमानीय सकलम् यमीड्यं पश्यन्ति प्रवरमतयो मायिनमसौ शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः पृथिव्यां तिष्ठन् यो यमयति महीं वेदनधरा यमीत्यादौ वेदो वदति जगतामीशममलम् नियन्तारं ध्येयं मुनिसुरनृणां मोक्षदमसौ शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः महेन्द्रादिर्देवो जयति दितिजानयस्य बलतो न कस्य स्वातन्त्र्यं क्वचिदपि कृतौ यत्कृतिमृते कवित्वादेर्गर्वं परिहरति योऽसौ विजयिनः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः नरातङ्कोत्तङ्कः शरणो भ्रान्तिहरणो घनश्यामः वामो व्रजशिशु वयस्योऽर्जुनसखः स्वयं भूर्भूतानां जनक उचिताचारसुखदः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः यदा धर्मग्लानिर्भूतभृतां
भवति जगतां क्षोभकरणी तदा लोकस्वामी प्रकटितवपुः सेतुधृगजः सतां धाता स्वच्छो निगमगणगीतो व्रजपतिः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः इति हरिरखिलात्माराधितः शङ्करेण श्रुतिविशदगुणोऽसौ मातृमोक्षार्थमाद्यः यतिवरनिकटे श्रीयुक्त आविर्बभूव स्वगुणवृत उदारः शङ्खचक्राब्जहस्तः।